सर्वेभ्यो नमो नमः। भवतां समेषां ईपीजी पाठशाला परियोजनायां सुस्वागतं व्याहरामि। अधुना पाठे अस्मिन् ईदूदेद्विवचनं प्रगृह्यम् अदसोमात् निपात एकाजनां संबुद्धौ शाकल्यस्येतावनार्षे मय उञो वो वा इति इमानि पंचसूत्राणि अधिकृत्य अहमत्र प्रतिपादयामि। आदौ ईदूदेद्विवचनं प्रगृह्यम् इति सूत्रस्य व्याख्यां पश्यामः। ईदूदेद्विवचनं प्रगृह्यम् इति सूत्रम् प्रगृह्यसंज्ञा विधीयते अनेन सूत्रेण। प्रगृह्यसंज्ञायाः प्रयोजनं तावत् प्लुतप्रगृह्याचिनित्यमिति सूत्रेण प्रकृतिभावसिद्धिः। प्लुताः प्रगृह्याः ये वक्ष्यन्ते ते अतिपरे अचिपरे नित्यं प्रकृत्या स्युः इति तदर्थः। अतः प्लुतात् प्रगृह्यात् यदा अच्परत्र भवति तदानीं तत्र सन्धिकार्यं न भवति इति तात्पर्यम्। एवं च प्रगृह्यसंज्ञायाः प्रयोजनं प्रकृतिभावः। ईदूदेत् द्विवचनं प्रगृह्यमिति पदच्छेदः अत्र बोध्यः। ईदूदेत् इति द्विवचनम् इत्यस्य विशेषणम्। विशेषणत्वात् येन विधिस्तदन्तस्य इति सूत्रेण तदन्तविधिर्भवति। तेन ईदन्तम् ऊदन्तम् एदन्तं च द्विवचनम् इत्यर्थः लब्धः। द्विवचनम् इति अम् औषस् एतेषां त्रयाणां प्रत्ययानां संज्ञा। तः द्विवचन शब्देन प्रत्ययाः कथ्यन्ते। तथापि नात्र प्रत्ययग्रहण परिभाषया प्रत्ययग्रहणे यस्मात् सहवीतः तदादेः तदन्तस्य ग्रहणमिति प्रत्ययग्रहण परिभाषया द्विवचनान्तस्य ग्रहणं नास्ति। सुप्तिङन्तं पदम् इति सूत्रे अन्तग्रहणेन संज्ञाविधौ प्रत्ययग्रहणे तदन्तग्रहणभावस्य ज्ञापितत्वात्। संज्ञाविधायकशास्त्रे प्रत्ययः उपात्तश्चेदपि प्रत्ययेन प्रत्ययान्तं न गृह्यते इति संज्ञाविधौ प्रत्ययग्रहणेन तदन्तग्रहणमिति परिभाषायाः अर्थः। अतः प्रगृह्यसंज्ञा विधीयते अनेन सूत्रेण इत्यतः अत्रापि द्विवचनशब्देन द्विवचनान्तस्य ग्रहणं नास्ति प्रत्ययग्रहण परिभाषया। तथा च ईदन्तम् ऊदन्तम् एदन्तं च यद्विवचनं तत्प्रगृह्यसंज्ञं स्यात् इत्यर्थः लब्धः। एतेन कुमार्योः आगारं कुमार्यागारं वध्वोः आगारं वध्वागारम् इत्यादौ प्रगृह्यसंज्ञाभावात् न प्रकृतिभावः। कुमार्योरागारम् इत्यत्र षष्ठी तत्पुरुषसमासः। कुमारी ओस् आगार सु इत्यवस्थायां षष्ठीति सूत्रेण समासे सुपः लुकि च कुमारी आगार इति स्थितिः। प्रत्ययलोपे प्रत्ययलक्षणमित्यनेन अत्र द्विवचनान्तत्वमानीय ईदन्तं द्विवचनान्तमिदमिति मत्वा अत्र प्रगृह्यसंज्ञा स्यात्। प्रगृह्यसंज्ञाद्वारा प्रकृतिभावश्च स्यात्। परन्तु द्विवचनम् इति प्रत्ययत्वेपि अत्र संज्ञाविधित्वात् तदन्तग्रहणाभावात् कुमारी आगारमित्यत्र प्रगृह्यसंज्ञा नास्ति। तत्र द्विवचनप्रत्ययस्य ईदन्तत्वाभावात् ऊदन्तत्वाभावात् एदन्तत्वाभावात् द्विवचनान्तस्यैव तत्र ईदन्तत्वात् ऊदन्तत्वात् अत्र प्रगृह्यसंज्ञा न प्रवर्तते इति। द्विवचनान्तं प्रगृह्यं स्याद् इति तु प्राचः प्रमाद एव इति बोध्यः। तथा च ईदन्तद्विवचनप्रत्ययस्य ऊदन्तद्विवचनप्रत्ययस्य एदन्तद्विवचनप्रत्ययस्य प्रगृह्यसंज्ञा भवति अनेन सूत्रेण। ईदन्तद्विवचनप्रत्ययस्य ऊदन्तद्विवचनप्रत्ययस्य अप्रसिद्धत्वात् ईद्रूपद्विवचनप्रत्ययस्यैव ऊद्रूपद्विवचनप्रत्ययस्यैव व्यपदेशिवद्भावमादाय प्रगृह्यसंज्ञा क्रियते। व्यपदेशिवद्भावः नाम विशिष्टः अपदेशः व्यपदेशः मुख्यव्यवहारः इत्यर्थः। व्यपदेशः अस्यास्ति इति व्यपदेशी व्यपदेशिनि इव व्यपदेशिवत्। मुख्यव्यवहारवती ये व्यवहाराः ते व्यवहाराः मुख्यव्यवहाराभाववती च भवन्ति इति परिभाषायाः अर्थः व्यपदेशिवदेकस्मिन् इत्यस्य। एवं च ईद्रूपद्विवचनप्रत्ययस्य ऊद्रूपद्विवचनप्रत्ययस्य च ईदन्तद्विवचन
ऊदन्तद्विवचन व्यवहाराभावात् अत्र व्यपदेशिवद्भावमादाय तस्यैव ईदन्तद्विवचन प्रत्ययत्वम् ऊदन्तद्विवचन प्रत्ययत्वं च ग्राह्यम्। एवं च हरि शंभु इत्यादि तु द्विवचन प्रत्ययान्तम् ऊदन्तं भवति, तत्र द्विवचन प्रत्ययः न ईदन्तः न ऊदन्तः, अतः तत्र प्रगृह्यसंज्ञा न स्यात्, परन्तु इष्यते। अतः व्यपदेशिवद्भावेन केवलस्य ईद्रूपस्य ऊद्रूपस्य द्विवचन प्रत्ययस्य प्रगृह्यसंज्ञा क्रियते। तेन हरि शंभु इत्यादौ च प्रगृह्यसंज्ञा सिद्धा भवति। तेन हरि एतौ शंभु इमौ इत्यादौ प्रगृह्यसंज्ञा प्रयुक्तः प्रकृतिभावः सिद्धः। पचेते इति तु एदन्तं यद्विवचनं तदन्तं पदमिदं। तत्र आताम् इति प्रत्ययः तस्य प्रत्ययस्य टितात्मनेपदानां टेरे इति सूत्रेण आतामः टेहे आमः एत्वे आते इति रूपं भवति। एवं च आते इति एदन्तत्वं तत्र तस्य संभवति तस्य द्विवचन प्रत्ययस्य। अतः एदन्तद्विवचन प्रत्ययः प्रसिद्धः। एदन्तद्विवचन प्रत्ययस्य प्रसिद्धत्वात् विना व्यपदेशिवद्भावं तत्र प्रगृह्यसंज्ञा सिद्धा भवति। तेन पचेते इमौ इत्यादौ प्रकृतिभावः सिद्ध्यति। हरि एतौ इत्यादौ इको सवर्णे शाकल्यस्य ह्रस्वश्च इति सूत्रेण ह्रस्वः प्रकृतिभावश्च भवतु इति चेत् न। प्लुतप्रगृह्याचिनित्यम् इति सूत्रे नित्यग्रहणात् न ह्रस्व प्रकृतिभावौ भवतः अत्र। ततः परं कश्चन विचारः अत्र प्रस्तूयते। मणिवोष्ट्रस्य लम्बेते प्रियवत्सतरौ मम इति कश्चन भारतप्रयोगः वर्तते। तत्र वाक्ये मणि इव मणिव इति प्रयुक्तः दृश्यते। तस्मिन् प्रयोगे आक्षेपः क्रियते मणि इति शब्दस्य ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रेण प्रगृह्यसंज्ञाया सत्वात् तत्र प्रकृतिभावेन खलु भाव्यं, कथं तत्र सन्धिनिर्देशः कृतः मणिव इति प्रश्नः। तस्य समाधानम् उच्यते मणिव इत्यत्र इव शब्दः नास्ति। इव शब्दार्थे वशब्दः अथवा वा शब्दः वर्तते। एवं सति मणि व इति तत्र पदविभागः बोध्यः। इवार्थे वशब्दस्य तत्र सत्वात् इव शब्दाभावात् नः सः सन्धिनिर्देशः। अतः मणिव इति भारतप्रयोगः युक्त एव। इवार्थे वशब्दस्य वा शब्दस्य वा सत्वे मेदिनीकोशं च प्रमाणत्वेन प्रदर्शयति अत्र ग्रन्थकारः। वं प्रचेतसि जानीयात् इवार्थे च तदव्ययम् इति मेदिनीकोशे दृश्यते। अमरकोशश्च अत्र प्रमाणं वर्तते। ववा यथा तथैवैवं साम्ये इति अमरकोशे उपलभ्यते। तद्व्याख्यायां शात्रवं व पपुर्यशः इति इवार्थे वशब्दस्य प्रयोगे कालिदासप्रयोगश्च उदाहृतः। एवं च मणिवोष्ट्रस्य मणिव इत्यत्र सन्धिर्नास्ति, तत्र वशब्दः वर्तते, अतः सः प्रयोगः युक्तः इति। ततः परम् अदसोमात् इति सूत्रस्य व्याख्यां पश्यामः। अदसोमात् इति हि सूत्रम् ईदूदे द्विवचनं प्रगृह्यमित्यस्मात् सूत्रात् ईदूत् इति प्रगृह्यमिति च अनुवर्तते। अनेनापि सूत्रेण प्रगृह्यसंज्ञा विधीयते। अदसः इति अवयवार्थे षष्ठी, मात् इति दिग्योगलक्षणा पंचमी, तथा च अधशब्दावयवो यो मकारः ततः परौ ईदूतौ प्रगृह्यौ स्तः इति अस्य सूत्रस्य अर्थः संपद्यते। ईदूदेत् इति यद्यपि समस्तं पदं तथापि ततः ईदूत् इत्येतदेव अत्र संबध्यते, एत् इति तु न संबध्यते। तस्य विवरणं स्वयम् अग्रे क्रियते। अधशब्दात् प्रथमा द्विवचन विवक्षायाम् अथवा द्वितीया द्विवचन विवक्षायाम् औ प्रत्यये कृते अदस् औ इति स्थिते त्यदाद्यत्वे पररूपे अद औ इति जाते वृद्धौ कृतायाम् अदौ इति जाते अदसोसेर् दादु दोमः इति सूत्रेण दस्य मकारादेशे औकारस्य च ऊकारे कृते अमु इति रूपम्। इयं प्रक्रिया तु पुल्लिङ्गे बोध्या। स्त्रियां तु त्यदाद्यत्व पररूपोत्तरं स्त्रीत्व विवक्षायां टापि अदा औ इति जाते औङः शीभावे अनुबंधलोपे गुणे अदे इति जाते ततः अदसोसेर् दादुदोमः इति सूत्रेण मुत्वे
अमु इति रूपं बोध्यम्। अत्र अधशब्दावयव मकारात् परत्र ऊकारस्य सत्वात् तस्य प्रगृह्यसंज्ञा सिद्धा भवति अधसोमादिति सूत्रेण। तेन अमु आसाते इत्यत्र प्रगृह्यसंज्ञा प्रयुक्त प्रकृतिभावः सिद्ध्यति। इदमस्य उदाहरणं भवति प्रगृह्यसंज्ञा प्रयुक्त प्रकृतिभावस्य। अधशब्दात् प्रथमा बहुवचन विवक्षायां जसि अनुबंधलोपे त्यदादत्वे पररूपे जसः शीभावे अद ई इति जाते गुणे अदे इति जाते एतईद् बहुवचने इति सूत्रेण दस्य मकारादेशे एकारस्य ईकारादेशे अमी इति रूपम्। अमी इत्यस्य अधसोमात् इति सूत्रेण प्रगृह्यसंज्ञा अधशब्दावयव मकारात् परत्र ईकारस्य सत्वात् अमी इत्यस्य प्रगृह्यसंज्ञायाम् अमी ईशाः इत्यत्र तत्प्रयुक्त प्रकृतिभावश्च सिद्ध्यति। च अमी ईशा इत्यत्र सवर्णदीर्घे प्राप्ते सवर्णदीर्घं बाधित्वा प्रगृह्यसंज्ञाया सत्वात् अत्र प्रकृतिभावः। एवमेव अमु आसाते इत्यत्र यनादेशे प्राप्ते प्रकृतिसंज्ञाया सत्वात् तत्रापि प्रकृतिभावो भवति, सन्धिर्न भवति। अत्र कश्चन प्रश्नः समुदेति। अमु इत्यस्य ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रेणैव प्रगृह्यसंज्ञाया सिद्धा भवति, अतः अत्र उकारानुवृत्ति किमर्थम् इति। अधशब्दस्य प्रथमा द्वितीया द्विवचने पुंसि स्त्रियां च अमु इत्येव रूपम्, परन्तु प्रक्रियायां वैलक्षण्यम् अस्ति। पुंसि त्यदाद्यत्व पररूपोत्तरं वृद्धौ ततः मुत्वे अमु इति रूपसिद्धिः। स्त्रियां तु त्यदाद्यत्व पररूपोत्तरं स्त्रीत्व विवक्षायाः सत्वात् ताप्यकृते ततः परं सवर्णदीर्घे अदा औ इति जाते शीभावे ततः गुणे ततः परं मुत्वे अमु इति रूपसिद्धिः इति प्रक्रियायाम् ईषद् भेदः अस्ति पुंसि स्त्रियां च वर्तमानयोः अमु शब्दयोः। अत्र मुत्वविधायकशास्त्रस्य त्रैपादिकत्वात् ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रदृष्ट्या मुत्वस्य असिद्धत्वात् अदौ इति पुंसे अदे इति स्त्रियां च तद्दृष्ट्या सत्वात् स्त्रियाम् अदे इति एदन्तद्विवचनस्य सत्वात् ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रेण स्त्रियां प्रगृह्यसंज्ञा सिद्ध्येत्। परन्तु पुंसि मुत्वस्य असिद्धत्वेपि प्रगृह्यसंज्ञा दुर्लभा, यतः पुंसि ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रेण अदौ इति स्थितेः दर्शनात्। अतः पुंसि अमु इत्यस्य प्रगृह्यसंज्ञा सिद्धये अधसोमात् इति सूत्रम् आरब्धम्। आरब्धेऽपि तस्मिन् सूत्रे अधसोमात् इति सूत्रस्य च प्रथमाध्यायस्थत्वेन तद्दृष्ट्यापि त्रैपादिकस्य मुत्वस्य असिद्धत्वात् आरब्धेऽपि तस्मिन् सूत्रे तत्र ऊदन्तत्वाभावात् द्विवचनप्रत्ययस्य इदं सूत्रं च निष्प्रयोजनमेव इति चेत् न। आरम्भसामर्थ्यात् अधसोमात् इति सूत्रदृष्ट्या त्रैपादिकस्य मुत्वस्य सिद्धत्वं कल्प्यते, अन्यथा सूत्रारम्भः अत्र सर्वात्मना व्यर्थो भवति। अतः पुंसि अमु इत्यस्य ऊकार विषये प्रगृह्यसंज्ञा सिद्धये सूत्रमिदम् आरब्धम्। एवं च पुंसि यद् अमु इति रूपं तस्य प्रगृह्यसंज्ञा सिद्ध्यर्थं सूत्रमिदम् आरब्धम्। स्त्रियां यो अमु शब्दः तत्र तावत् मुत्वस्य असिद्धत्वात् एदन्तत्वस्य तत्र सत्वात् अदे इति वर्तमानत्वात् तत्र ईदूदे द्विवचनं प्रगृह्यम् इति सूत्रेणापि प्रगृह्यसंज्ञा सम्पादयितुं शक्यते। पुंसि तावत् सोऽप्यवकाशः नास्ति। एवं च पुंसि वर्तमानस्य अमु इति शब्दस्य प्रगृह्यसंज्ञा सम्पादनाय सूत्रमिदम् आवश्यकमेव। अत्रापि सूत्रारम्भसामर्थ्यात् मुत्वस्य असिद्धत्वं नास्ति इति कल्प्यते। अत्र तदुपरि कश्चन आक्षेपः समुदेति। कथम् आरम्भसामर्थ्यात् इत्युक्तम्? अनोप्रगृह्यस्य अनुनासिकः इति अनुनासिकप्रतिषेधविषये तस्य चारितार्थ्यमस्ति। कथमिति चेत् उच्यते अनोप्रगृह्यस्य अनुनासिकः इति सूत्रेण अप्रगृह्यस्य अणः अनुनासिकः विधीयते। प्रगृह्यस्य च तत्सूत्रं त्रैपादिकं मुत्वविधायकसूत्राणि परत्र च वर्तते। अनोप्रगृह्यस्य अनुनासिकः इति इदं सूत्रमपि त्रैपादिकमेव, परन्तु मुत्वविधायकसूत्रात् परत्र वर्तते। च कार्यकालपक्षे अणः अनुनासिको न इति च अर्थः सिद्ध्यति। संज्ञासूत्राणां विधिदेशीयत्वात् अधसोमादिति सूत्रस्य
अनुनासिक निषेध विधौ उपस्थित्यां मुत्व विधायक शास्त्र दृष्ट्या अणोप्रगृह्य अनुनासिकः इत्यस्य परत्वात् तदैकवाक्यतापन्नस्य अधसोमादिति सूत्रस्य च परत्वं सिद्ध्यति। एवं सति मुत्व विधायके सूत्रे उपस्थितस्य पूर्वत्रासिद्धम् इति सूत्रस्य पूर्वशब्देन अधसोमादित्यस्य ग्रहणं न भवति, यतः तस्य सूत्रस्य अणोप्रगृह्य अनुनासिक इत्यत्र उपस्थितत्वात्। अतः अणोप्रगृह्य अनुनासिकः इति सूत्रेण एकवाक्यतापन्नस्य अधसोमादिति सूत्रस्य दृष्ट्या मुत्वस्य सिद्धत्वात् तत्र प्रगृह्यसंज्ञा संपादनद्वारा अनुनासिक प्रतिषेधेन चारितार्थ्यम् अस्त्येव अधसोमादिति सूत्रस्य। अतः आरंभ सामर्थ्यात् अधसोमादिति सूत्र दृष्ट्या मुत्वस्य असिद्धत्वं न इति कथमुक्तम् इति आक्षेपः कृतः। तस्य समाधानमुच्यते। अमु अमी इत्यनयोः शब्दयोः अनुनासिक प्रतिषेधः अनोप्रगृह्यादसो अनुनासिकः इति न्यासरचनेन साधयितुं शक्यते अधः शब्दस्य प्रगृह्यसंज्ञां विनैव। परन्तु प्लुतप्रगृह्याच नित्यम् इत्यत्रापि अधसोमादित्यस्य उपस्थित्या तद्देशीयत्वेन अधसोमादिति सूत्रदृष्ट्या मुत्वस्य असिद्धत्वात् तदाधारेण आरंभ सामर्थ्यात् अधसोमादिति सूत्रस्य मुत्वस्य असिद्धत्वं न इति कल्प्यते। अतः अधसोमाद् इत्यारंभ सामर्थ्यात् मुत्वस्य असिद्धत्वं न। एवं च अर्थात् अधसोमादिति सूत्रस्य यथा वा अणोप्रगृह्य अनुनासिकः इत्यत्र उपस्थितिः काल्यकालपक्षे तद्वदेव प्लुतप्रगृह्याच नित्यम् इत्यत्रापि उपस्थितिर्भवति। प्लुतप्रगृह्याच नित्यं तावत् मुत्वविधायक शास्त्रात् पूर्वत्र वर्तते सपादसप्ताध्यायीस्थम्। अतः तत्सूत्रोपस्थितेन अधसोमादिति सूत्रेण अथवा तत्सूत्रोपस्थितस्य अधसोमादिति सूत्रस्य दृष्ट्या मुत्वविधायक शास्त्रस्य असिद्धत्वात् तदानीं प्रगृह्यसंज्ञा विधानम् अधसोमादिति सूत्रेण तत् सर्वात्मना व्यर्थमेव भवति। अतः अधसोमादित्यारंभ सामर्थ्यात् मुत्वस्य असिद्धत्वं न इति कल्प्यते। एवं च अस्य सूत्रस्य मुख्यं प्रयोजनं तु अमु इति पुंसि अधः शब्द एव उदाहरणम्। तद्योतनायैव अमु इत्यस्य रामकृष्णौ इति विशेषणम् आयोजितम् उदाहरण प्रदर्शनावसरे रामकृष्णौ अमु आसाते इति। ततः परम् एत् इति अत्र न सम्बध्यते इति पूर्वमुक्तम्। तत् किमर्थम् इति विचारः इदानीं प्रस्तूयते। माद्ग्रहणात् ईदूदेदित्यतः एदित्यस्य न अनुवृत्तिः भवति। अधः शब्दावयवमकारात् परत्र एकारस्यैव असत्वात्। यदि माद्ग्रहणं न स्यात् तर्हि एकारोप्यनुवर्तेत, तर्हि अमुके इत्यस्य प्रगृह्यसंज्ञा स्यात्। एवं सति अमुके अत्र इत्यत्र प्रगृह्यसंज्ञा प्रयुक्त प्रकृतिभावः स्यात्, अनिष्टं स्यात्। इष्यते तु अत्र संहिताकार्यम्। परन्तु माद्ग्रहणात् एकारानुवृत्तिर्नास्ति, अतः नास्ति सः दोषः। ईदूत् सप्तम्यर्थे प्रगृह्यम् अधसः एच्च इति सूत्रप्रणयनम् अत्र कर्तुं शक्यम्। ईदूदे द्विवचनं प्रगृह्यम् अधसोमात् ईदूतौ च सप्तम्यर्थे इति सूत्रक्रमस्य यत् फलं तदेव अस्य क्रमस्य च फलम्। ईदूत् सप्तम्यर्थे प्रगृह्यम् इति सूत्रं तत्र ईदन्तस्य ऊदन्तस्य च प्रगृह्यसंज्ञा विधीयते। सप्तम्यर्थे वर्तमानस्य ईदन्तस्य ऊदन्तस्य च प्रगृह्यसंज्ञा विधीयते इत्यर्थः। ततः परम् अधसः इति सूत्रं तत्र ईदूत् इति सम्बध्यते। ततः परम् एच्च इति एकं सूत्रं तत्र प्रगृह्यम् इति च अनुवर्तते। एवं रीत्या ईदूदे द्विवचनं प्रगृह्यम् अधसोमात् ईदूतौ च सप्तम्यर्थे इति त्रयाणां सूत्राणां प्रणयनस्य यत् फलं तदेव फलम् अस्मिन् क्रमेऽपि लभ्यते। किञ्च माद्ग्रहणावश्यकता च नास्ति इति लाघवं च दृश्यते अत्र। एकदेशानुवृत्तिक्लेशश्च नास्ति एतादृशसूत्रविन्यासे इति अपरं वैलक्षण्यम्। अतः एतादृशसूत्रविन्यासः भवितुं शक्यमासीत्, परन्तु स्पष्टप्रतिपत्तये ईदूदे द्विवचनं प्रगृह्यम् अधसोमात् ईदूतौ च सप्तम्यर्थे इति सूत्रप्रणयनं कृतं पाणिनिना इति बोध्यम्। एतावता अत्र अधसोमादिति सूत्रस्य यो विचारः सः प्रतिपादितः। इतः ऊर्ध्वं निपात एका जनाङ् इति सूत्रमधिकृत्य पश्यामः। निपात एका जनाङ् इति सूत्रं निपातः एकाज् अनाङ् इति पदच्छेदः अत्र बोध्यः। ईदूदे द्विवचनं प्रगृह्यम् इत्यस्मात् सूत्रात् प्रगृह्यम् इति पदम् अनुवर्तते। अनेन सूत्रेण प्रगृह्यसंज्ञा विधीयते।
एकश्चासौ अच् एकाच् इति कर्मधारयः अत्र बोध्यः। न आङ् अनाङ् इति पर्युदासः। तथा च आङ् भिन्नः एकाज् यः निपातः सः प्रगृह्य स्यात् इति अस्य सूत्रस्य अर्थः लब्धः। अनाङ् इत्यस्य आङ् भिन्नः आङ् सदृशः इति पर्युदासाश्रयणादेव अज्रूपे निपाते लब्धे पुनः निपातग्रहणम् ओत् इति उत्तरसूत्रे अनुवृत्त्यर्थं स्पष्टार्थम् इहैव कृतम्। इत ऊर्ध्वम् अस्य सूत्रस्य उदाहरणं पश्यामः। इ इन्द्रः इत्यत्र इ इति एकाज्भूतस्य निपातस्य प्रगृह्यसंज्ञा अनेन सूत्रेण भवति। तत्प्रयुक्तः प्रकृतिभावश्च सिद्ध्यति। इ इन्द्रः। उ उमेशः इत्यत्र उ इति विस्मयार्थे एकाज्भूतस्य निपातस्य प्रगृह्यसंज्ञा अनेन सूत्रेण सिद्ध्यति। तत्प्रयुक्त प्रकृतिभावश्च भवति। उ उमेशः इति रूपं सिद्ध्यति। ततः परम् आ एवम् इत्यत्र च आ इति एकाज्भूतस्य निपातस्य अनेन सूत्रेण प्रकृतिसंज्ञायां तत्प्रयुक्त प्रकृतिभावः। अत्र आ इति निपातः आङ् भिन्नः। आङ् इति निपाते ङकारस्य अनुबन्धस्य लोपे यद्यपि आकार एव अवशिष्यते स च आकारः ङित् भवति। पूर्वोक्तोदाहरणे तु आकारः न ङित्। अतः अङितः आकारस्य एकाज्भूतस्य निपातस्य प्रगृह्यसंज्ञा भवति अनेन सूत्रेण। ङितः आकारस्य तु प्रगृह्यसंज्ञा अनेन सूत्रेण न भवति। तर्हि एवं मनसि काचित् विचिकित्सा समुदेति। निपातस्य एकाज्भूतस्य आकारस्य ङित्वम् अङित्वं च कथं परिज्ञातुं शक्यते? यतः अनुबन्धलोपोत्तरम् आ इत्येव विशिष्यते ङिदाकारे। यस्तावत् अङित् तत्रापि आकार एव श्रूयते। च श्रवणे रूपे च उभयोः तुल्यत्वात् कः आकारः ङित् कः आकारः अङित् इति कथं परिज्ञातुं शक्यते इति प्रश्नः आयाति। तदेतदुच्यते अनया कारिकया अस्यैव संशयस्य निवृत्तिर्क्रियते अनया कारिकया। ईषदर्थे क्रियायोगे मर्यादाभिविधौ च यः एतमातं ङितं विद्यात् वाक्यस्मरणयोर् अङित् इति। ईषदर्थे क्रियावाचकयोगे मर्यादार्थे अभिविध्यर्थे च यः आकारः सः ङित् इति वेद्यम्। वाक्यस्मरणयोः वर्तमानः आकारः अङित् इति च ज्ञातव्यम्। तथा च ङिदाकारस्य प्रगृह्यसंज्ञा न भवति। न तत्र प्रकृतिभावश्च। अङिदाकारस्य प्रगृह्यसंज्ञा तत्प्रयुक्त प्रकृतिभावश्च भवति। अतः आ एवं नु मन्यसे इत्यादौ आकारस्य अङित्वात् वाक्यस्मरणार्थे तत्र वर्तमानत्वात् तत्र सः आकारः अङित् भवति। अङित्वात् तस्य प्रगृह्यसंज्ञाया सत्वात् तत्प्रयुक्त प्रकृतिभावश्च भवति तस्मिन् उदाहरणे। एतदूर्ध्वम् अत्र अस्य सूत्रस्य विचारः अत्र समाप्तः। एतदूर्ध्वं सम्बुद्धौ शाकल्यस्येतावनार्षे इति सूत्रम् अधिकृत्य पश्यामः। सम्बुद्धौ शाकल्यस्येतावनार्षे इति हि सूत्रम्। सम्बुद्धौ शाकल्यस्य इतौ अनार्षे इति पदच्छेदः। ओत् इति सूत्रम् अनुवर्तते। सम्बुद्धौ इति सप्तमी ओत् इत्यत्र अन्वेति। सा च सप्तमी निमित्त सप्तमी। तथा च सम्बुद्धिनिमित्तकः ओकारः इत्यर्थः लब्धः। तथा च सम्बुद्धिनिमित्तकः ओकारः वा प्रगृह्यः अवैदिक इतौ परे। अनार्ष इति शब्दः इतौ इत्यत्र अन्वेति। अनार्ष इत्यस्य अवैदिकः इत्यर्थः। एवं च अवैदिक इतौ परे सम्बुद्धिनिमित्तक ओकारः वा प्रगृह्यः भवति इत्यस्य सूत्रस्य अर्थः निष्पन्नः। हे विष्णो इति अत्र हे विष्णो इत्यत्र ओकारः सम्बुद्धिनिमित्तकः। सम्बुद्धिनिमित्तकत्वात् ओकारस्य अत्र अनार्ष इति शब्दे परे प्रगृह्यसंज्ञा सिद्ध्यति विकल्पेन। तेन तत्र प्रगृह्यसंज्ञा प्रयुक्त प्रकृतिभावश्च सिद्ध्यति। हे विष्णो इति रूपं प्रगृह्यसंज्ञाया वैकल्पिकत्वात् तदभावपक्षे अवादेशे विष्णौ इति जाते लोपशाकल्यस्य इति सूत्रेण विकल्पेन वकारलोपे विष्ण इति रूपं। लोपस्य च वैकल्पिकत्वात् तदभावपक्षे विष्णौ इति रूपं च सिद्ध्यति। एवं च अत्र विष्णो इति विष्ण इति विष्णौ इति त्रीणि रूपाणि सिद्ध्यन्ति। अत्र पुनः कश्चन विचारः। सम्बुद्धौ इति पदं किमर्थम् अत्र सूत्रे इति प्रश्नः। सम्बुद्धौ इति पदाभावे अहो इति इत्यत्र च ओकारात् परत्र इति शब्दस्य सत्वात् विकल्पेन प्रगृह्यसंज्ञा स्यात् अनेन सूत्रेण। इष्यते तु नित्यतया ओत् इति सूत्रेण प्रगृह्यसंज्ञा। ओत् इति सूत्रेण ओदन्तस्य निपातस्य प्रगृह्यसंज्ञा विधीयते। तेन अहो ईशाः इत्यत्र प्रगृह्यसंज्ञा द्वारा प्रकृतिभावः सिद्ध्यति।
प्रकृतसूत्रे सम्बुद्धौ इति पदाभावे अवैदिक इतौ परे ओकारस्य वा प्रगृह्यसंज्ञा विधानात् तेन सूत्रेण अहो इति इत्यत्र परत्वात् विकल्पेन प्रगृह्यसंज्ञा स्यात्। अहो इति इत्यत्र ओदित्यस्मात् सूत्रा सम्बुद्धौ शाकल्यस्य एतावनार्षे इति सूत्रस्य परत्वात् सम्बुद्धिग्रहणाभावे परत्वेन हेतुना अनेन सूत्रेण विकल्पेन प्रगृह्यसंज्ञा स्यात्। इष्यते तु नित्यतया, इष्यते तु ओदन्तनिपातत्वात् ओत् इति सूत्रेण नित्यतया। अतः तत्र विकल्पेन प्रगृह्यसंज्ञा बाधनाय तत्र सम्बुद्धिग्रहणं कृतम्। एवं सति तत्र ओकारस्य सम्बुद्धिनिमित्तकत्वाभावात् न विकल्पेन प्रगृह्यसंज्ञा अपितु ओत् इति सूत्रेण नित्यतया एव प्रवर्तते। अत्र पुनः आक्षेपः क्रियते अहो इति इत्यत्र विकल्पेन प्रगृह्यसंज्ञायां तदभाव पक्षे ओत् इति सूत्रेण पुनः प्रगृह्यसंज्ञायां नात्र रूपे विशेषः इति शब्दातिरिक्त स्थले ओदन्तस्य निपातस्य ओत् इति सूत्रेण प्रगृह्यसंज्ञा भवति। निपातातिरिक्ते ओकारस्थले सम्बुद्धौ शाकल्यस्य तावनार्षे इत्यस्य चारितार्थ्यम्। उभयोः अहो इति इत्यत्र समावेशः। सम्बुद्धौ शाकल्यस्य तावनार्षे इति सूत्रेण परत्वात् विकल्पेन प्रगृह्यसंज्ञायां तदभाव पक्षे ओत् इति सूत्रस्य प्रवृत्तेः सावकाशत्वात् प्रगृह्यसंज्ञा सत्त्वे असत्त्वे वा फले भेदो नास्ति। अतः सम्बुद्धिग्रहणं व्यर्थमेव इति तन्न परत्वेन विकल्प प्रवृत्तौ आदौ परत्वेन विकल्प प्रवृत्तौ अभावपर्यन्तमप्यस्य वैकल्पिकशास्त्रस्य व्यापारात् सकृद्गदौ विप्रतिषेधे यद् बाधितं तद् बाधितमेव इति न्यायेन परत्वाद् ओत् इति सूत्रं बाधित्वा विकल्पेन प्रगृह्यसंज्ञायां प्रवृत्तायां पुनः ओत् इत्यस्य प्रवृत्तिः नैव भवति। अतः अहो इति इत्यत्र विकल्प प्रगृह्यसंज्ञा भावनार्थं सम्बुद्धिग्रहणं कर्तव्यमेव। एवं च सम्बुद्धिग्रहणाभावे परत्वात् अहो इति इत्यत्र सम्बुद्धौ शाकल्यस्य तावनार्षे इति सूत्रेण प्रगृह्यसंज्ञा स्यात् इति दीक्षितः अभिप्रैति। अस्मिन् विषये शब्दरत्नकारः विप्रतिपद्यते। सम्बुद्धिग्रहणाभावे परत्वाद् विकल्पेन प्रगृह्यसंज्ञा स्यात् इति यदुक्तं तन्न युक्तम्। इति शब्द निरपेक्षत्वाद् ओदन्तस्य निपातस्य ओत् इति सूत्रेण विधीयमाना प्रगृह्यसंज्ञा अंतरंगा भवति। इति शब्द सापेक्षत्वाद् सम्बुद्धौ शाकल्यस्य तावनार्षे इति सूत्रेण विधीयमाना प्रगृह्यसंज्ञा बहिरंगा। अतः परात् अंतरंगस्य बलवत्वात् अहो इति इत्यत्र नित्यतया एव प्रगृह्यसंज्ञा भवति। तथा च सम्बुद्धिग्रहणस्य किं प्रयोजनम् इति प्रश्ने निपातपदानुवृत्ति वारणाय तत् इति वक्तव्यम्। अन्यथा सम्बुद्धिग्रहणाभावे ओदन्तस्य निपातस्य इति शब्दे परे विकल्पापत्तिः तन्नेष्यते। नित्य विकल्प विध्योः अत्र युगपत् प्रवृत्तावपि विरोधाभावेन परत्वाद् विकल्पेन प्रगृह्यसंज्ञा स्यात् इति यदुक्तं तदसंगतमेव। अतः परत्वाद् इत्यस्य अपवादत्वाद् इत्यर्थः वक्तव्यः। अर्थात् परत्वाद् इत्यस्य उत्कृष्टत्वात् अपवादशास्त्रम् उत्कृष्टम्, अतः परत्वाद् इत्यस्य अपवादत्वाद् इत्यर्थः अत्र बोध्यः। सम्बुद्धिग्रहणाभावे निपातपदानुवृत्तौ इति शब्दे परे ओदन्तस्य निपातस्य विकल्पेन प्रगृह्यसंज्ञा इति शब्दातिरिक्ते परे ओदन्तस्य निपातस्य नित्या प्रगृह्यसंज्ञा इति शब्दे परे अपवादत्वाद् विकल्पेन प्रगृह्यसंज्ञा आपद्येत अनेन सूत्रेण। अतः तद्वारणाय सम्बुद्धिग्रहणं कर्तव्यमेव इति शब्दरत्नकारस्य आशयः। इदं वैलक्षण्यं वर्तते शब्दरत्नकार दीक्षितयोः मते। इत ऊर्ध्वं मय उञो वो वा इति सूत्रस्य व्याख्या क्रियते। अत्र मय उञो वो वा इति सूत्रं मयः उञः वः वा इति पदच्छेदः। मयः इति पंचम्यन्तं पदं, उञः इति षष्ट्यन्तं पदं, वः इति प्रथमान्तं पदं। मयः परस्य उञः वः वकारादेशः विकल्पेन विधीयते अनेन सूत्रेण। किम् उ उक्तम् इत्यत्र मयः मकारात् परस्य उञः विकल्पेन वकारादेशे किं व उक्तम् इति रूपं सिद्ध्यति। किं व उक्तम् इति जाते मान्तस्य पदस्य अनुस्वारः स्यात् हलि इत्यर्थकेन मोनुस्वारः इति सूत्रेण मकारस्य अनुस्वारः प्राप्तः। मयौञो वा इति सूत्रेण मयौञो वा इति शास्त्रस्य मोनुस्वारः इति सूत्रापेक्षया परत्वात् उभयोरपि सूत्रयोः त्रैपादिकत्वेन पूर्वत्रासिद्धम् इति सूत्रेण त्रिपाद्यामपि पूर्वं प्रति परस्य असिद्धत्व बोधनात् अनुस्वारे कर्तव्ये वत्वस्य परशास्त्रस्य असिद्धत्वात् हल्परकत्वाभावात् नमकारस्य अनुस्वारः। अयं च विषयः पूर्वत्रासिद्धम् इति सूत्रे एव पूर्वत्रासिद्धम् इति सूत्रस्य अधिकारस्य फलत्वेन निरूपितम्।
किम उ इति इत्यत्र 28 रूपाणि सिद्ध्यन्ति, तेषां सिद्धि अत्र प्रदर्श्यते। किम उ इति लक्ष्यं। किम उ इति स्थिते उयः इति सूत्रेण विकल्पेन प्रगृह्यसंज्ञा भवति। तस्मिन् पक्षे उयः इति सूत्रेण विकल्पेन प्रगृह्यसंज्ञा इति पक्षे उयः उ इति सूत्रेण उयः विकल्पेन अनुनासिकादेशे किम उ इति जाते मय उयो वो वा इति सूत्रेण सानुनासिकस्य उकारस्य सानुनासिके वकारादेशे किम उ इति रूपम्। परन्तु एतत् कैयटानुरोधेन, यतः बस्य विधीयमानत्वेन तेन सवर्ण अग्राहकत्वात्, अतः तद्रूपं सानुनासिक वकारयुक्तं तद्रूपं चिन्त्यमेव। अनुनासिकादेशस्य च वैकल्पिकत्वात् तदभावपक्षे निरनुनासिक वकारादेशे किं विति इति रूपम्। एवं च किं विति किम उ इति किम उ इति चत्वारि रूपाणि अत्र सिद्ध्यन्ति। तत्र कृतवत्वे अनचिच इति सूत्रेण मकारस्य यनोमयो द्वे वाच्येति वार्तिकेन वकारस्य सानुनासिकस्य निरनुनासिकस्य च द्वित्वे 8 रूपाणि। द्वित्वस्य वैकल्पिकत्वात् तदभावपक्षे रूपद्वयमिति 10 रूपाणि भवन्ति। उयः इति प्रगृह्यसंज्ञाभावपक्षे मय उयो वो वा इत्यस्य असिद्धत्वात् इको यनचि इति यणि तस्य यनादेशस्य सिद्धत्वात् मस्य अनुस्वारे वापदान्तस्य इति सूत्रेण विकल्पेन परसवर्णे अनुनासिक वकारे 11 रूपम्। अनुनासिक वकारस्य द्वित्वे तस्य हलोयमामिलोपः इति सूत्रेण विकल्पेन लोपे तदभावपक्षे 12 रूपाणि। परसवर्णाभावपक्षे अनुस्वारस्य यर्त्वात् पाक्षिके द्वित्वे 2 आहत्य 14 रूपाणि। इति शब्दावयवस्य इकारस्य अणोप्रगृह्यनुनासिकः इति सूत्रेण अनुनासिके कृते 28 रूपाणि अत्र सिद्ध्यन्ति। एवञ्च किम उ इति इत्यत्र परंपरया 28 रूपाणि सिद्ध्यन्ति इति बोध्यं। विशेषतः अत्र कथम् एतेषां सिद्धिः इति प्रवणमनोरमा ग्रन्थात् बोध्या।